कुर्मो हरिवो मेदिनन्दवा देवीं वाचमजनगन्तदेवास्तां विश्वरूपाः पशवो वदन्ति सानामन्द्रे शमोर्जन्दुहानाधेनुर्वागस्मा न पदश्चुतयितो अलिं मुहूर्तस्य मुहूर्तोऽस्तु भगन्त्रिली गट्टिमेळं कोट्टालि गट्टिमेळं अयं मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु अयं मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु अयं मुहूर्तः शुभमुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु अयं मुहूर्तः मुहूर्तोऽस्तु काल्या मళ్ళీ వేయాలి తాగాలి 3 సార్లు కేశవాని స్వాహ 3 సార్లు తాగాలి మగవాళ్ళు 3 సార్లు విడివిడిగా తాగాలి నారాయణాని స్వాహ మాధవాని స్వాహ 4సారి చేయి కడుక్కోవాలి గోవిందాయ నమః అట్లాగే మగవాళ్ళు ఆడవాళ్ళకి వేయాలి చేతిలో చేయి కడుక్కోవాలి మళ్ళీ 3 సార్లు తాగాలి కేశవాయ నమః నారాయణాయ నమః మాధవాయ నమః గోవిందాయ నమః విష్ణవే నమః పరికల్పయామి యశవో నామ రూపాభ్యాం యా దేవి సర్వమంగళ तयो संस्मरणात्मं सान्तर्वतो जयमङ्गलं शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नौ स्थितं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दयबलं तदेव लक्ष्मीपदे तेङ्घ्रीगं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीवदयो भोजन्द्रवाणी धर्मकर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं प्रजामहिर्णं हरिं सर्वरासर्वकार्येषु नास्तेषां मङ्गलं येषां मृतिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जगस्तेषां गुणस्तेषां पराभवः येषां देवरश्यामो हृदयस्थो जनार्दनः आपदापहर्तारं दातारं सर्वसम्पदां भगवान् ओं भूः ओं भवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा बोध्योति प्रसोमृतं ब्रह्मभूर्भुवः श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे कल्याणमण्डपे समस्तदेवतां ब्राह्मणे हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन क्रोधिनाम संवत्सरे उत्तरायणे
Please subscribe Pragna Media. Please like, share, subscribe to Pragna Media. Pragna Media, please do like, share and subscribe. Please subscribe to Pragna Media. Please like, share and comment if you like the video. Pragna Media.